सर्वेभ्यः देशवासिभ्यः स्वातन्त्र्योत्सवस्य शुभकामनाः। साम्प्रतं संस्कृतवार्ताः श्रूयन्ताम्। स्वातन्त्र्योत्सवस्य शुभकामनाः वयम् 870तमं स्वातन्त्र्योत्सवम् आचरितुं सिद्धाः स्मः। दीर्घकालं पराधीना भारतीयाः बहुनां देशभक्तानां साहसेन प्रयत्नेन पराक्रमेण त्यागेन च स्वातन्त्र्यम् अलभन्त। दास्य श्रृङ्खलां चित्वा नूतनस्य राष्ट्रस्य चालनाम् आरभन्त। इदानीं विश्वस्य नानाराष्ट्राणां मध्ये वयं भारतीयाः इति गर्वेण वक्तुं शक्ताः। तत्र कारणीभूतानां स्मरणं कर्तव्यं कृतज्ञतया। लुण्ठने रताः आङ्ग्लाः देशं त्यक्त्वा गन्तुं सिद्धाः न आसन्। महात्मा मोहनदास करमचंद्र गांधी, पंडितः जवाहरलाल नेहरू, सरदारः वल्लभभाई पटेलः, सुभाष चंद्र बोस इति एतादृशानां स्मरणम् अद्य कर्तव्यम्। स्वातन्त्र्यप्राप्त्यनन्तरं देशस्य विभाजनम् अभवत्। पाकिस्तानं जन्म अलभत्। पाकिस्तानं जन्म अलभत। द्वयोः विवादश्च न शान्तः। ततः पुनः बांग्लादेशाख्यं नूतनं राष्ट्रम् अजायत। भारतदेशः शान्तिप्रियः तथाप्यन्ये विवादान् उत्पादयन्ति। चीनदेशात् भयं सदा वर्तते। अतः अनिच्छन्नपि भारतदेशः शस्त्रास्त्राणि उत्पाद्य सेनां सन्नद्धां रक्षति। भारतदेशस्य जनसंख्या अधिका, अतः समस्या अपि अधिकाः। तरुणेभ्यः उद्योगाः दातव्याः, कृषिवलाः सन्तृप्ता रक्षणीयाः, विविधधर्मानुयायिनां नानाभाषाभाषिणां सामरस्यं साधनीयम्। राज्यानि नदीजलाय यथा न युध्येरन् तथा व्यवस्था च करणीया। वक्तुं सुकरं कर्तुं दुष्करं। देशे श्रीमन्तः श्रीमत्तराः सञ्जाताः निर्धनाः दिवसे भोजनद्वयमपि न लभन्ते। एतद् अनन्तरं निवारणीयं। किन्तु कथं? दीर्घदर्शी प्रधानमन्त्री सर्वासां समस्यानां परिहारम् अन्वेषयितुम् अहर्निशं प्रयतते। सर्वेषां सहकारेण तस्य प्रयत्नाः सफली भवेयुः। अस्मिन् महत्त्ववति शुभ सन्दर्भे सर्वेषां भारतदेशवासिनां शुभं कामयते सुधर्म परिवार। वन्दे भारत मातरम, वन्दे भारत मातरम। प्रिय श्रोतारः, अग्रिमवार्तां पठामः। 870तम स्वातंत्र्य दिने प्रधानिना भाषणं नवदेहली। प्रधानमंत्री नरेंद्र मोदी अद्य दिल्ली नगरस्य ऐतिहासिक रक्तदुर्गात् 870तमे स्वातंत्र्य दिवसस्य उत्सवे राष्ट्रस्य नेतृत्वं करोति। सः राष्ट्रध्वजम् उत्तोलयति। प्रतिष्ठित स्मारकात् रक्तदुर्गात् राष्ट्रं सम्बोधयति च। अस्मिन् वर्षे स्वातन्त्र्य दिवसस्य विषयः विकसित भारतम् 47+200 इति। उत्सवः 47+200 वर्षपर्यन्तं देशस्य विकसित राष्ट्रे परिवर्तनस्य दिशि सर्वकारस्य प्रयत्नानाम् एकां शक्तिं प्रदातुं मञ्चरूपेण कार्यं करिष्यति इति रक्षा मन्त्रालयः अवोचत्। अस्मिन् राष्ट्रियोत्सवे 600 जनाः विशेषातिथयः आमन्त्रिताः। आदिवासी समुदायाः, कृषकाः इत्यादयः सन्ति। श्रोतारः, अग्रिमवार्तां पुनः वयं शृणुमः। प्रजाप्रभुत्व प्रक्रियाः प्रोत्साहते। नवदेहली। भारतस्य विदेशांग व्यवहार सचिव डॉक्टर एस जयशंकर अद्य भारतदेशः प्रपञ्चे सर्वत्र प्रजाप्रभुत्व प्रक्रियाः प्रोत्साहते
इति विश्वासं प्राकटयत्। सचिवः भारत अमेरिका देशयोः सम्बन्ध विकासम् अमेरिका देशे स्थितस्य भारतीय प्रवासी समूह विचारं च उद्दिश्य अभाषत। एवमेव सः वदन् यः कोऽपि वा अमेरिका देशस्य अध्यक्षः भवतु, भारत सर्वकारः नूतनाध्यक्षेण सह उत्सुकतया कार्यं निर्वहति। द्विपक्षीय संबंध वर्धने च भारतीय प्रवासिनः सकारात्मकाः अंशाः सन्ति। भारतीय प्रवासिनः विशिष्टा एव, यथा भारतीय प्रवासिनः मातृभूम्या सह संबंधम् आप्तवन्तः तथा न कस्यापि देशस्य प्रवासिनः आप्नुवन्। अतएव भारतीय प्रवासिनः अत्यन्तं निर्णायक क्षेत्रे विश्वासं सौकर्यस्तरं च सृजेयुः। ते भारत अमेरिका संबंधम अग्रिमस्तरं प्रति नूनं नयेयुः इति अभिप्रायत् सचिवः भविष्यत्काल संबद्ध प्रश्नम् एकम् उत्तरन् सम्प्रति जगत् असाधारण संकष्टावधिम् अनुभवन् वर्तते। अग्रिमेषु 5 वत्सरेषु महत् काठिन्यम् अनुभूयते। पश्चिम एशिया भागे रशिया उक्रेन देशयोः मिथश्च सम्पद्यमानं युद्धं पथ्यावाहनस्य संदर्भं जनयन् अस्ति। अतः अस्मिन् सन्निवेशे सम्बन्धानां पुनः समतोलनम् अनिवार्यम् अस्ति इति अकथत्। पुनः अग्रिम नूतन वार्तां शृणुमः। नैव सिद्धास्ति नवदेहली भारत जापान ब्राजील जर्मनी देशाः सुधारणं विना विश्वसंस्थायाः भद्रता मंडले जागतिक पथ्याह्वानानि सम्मुखीकर्तुं सिद्धा नैवास्ति इति अकथयन् भारतस्य उपस्थायी प्रतिनिधिः राजदूतः आर रवीन्द्रः चर्चायां भागं वहन् देशचतुष्टयस्य परतया भणितिम् अदात्। विश्व संस्थायाः भद्रता मंडल्याः सुधारणं प्रातिनिध्यस्य ह्रासं न परिहरति। तस्याः संयोजने असमतोलनं तु अवलोक्यत एव। अतः मंडली पथ्याह्वानानि सम्मुखीकर्तुं न शक्नोति। पथ्याह्वान सम्मुखीकरणे सिद्धताभावे अफ्रीका खण्डस्य लैटिन अमेरिका भागस्य च प्रातिनिध्याभावः एशिया पेसिफिक देशानां स्थायी प्रातिनिध्याभावश्च प्रधानं बीजम् इति सः अभिप्रायः। श्रोतारः पठामः पुनः अग्रिमवार्ता। कामिकेज ड्रोन अनावरणं। नवदेहली भारत राष्ट्रं 1,000 किलोमीटर व्याप्तिं गन्तुं मार्गानि स्वदेशी कामिकेज ड्रोन साधनानि अनावृतम् अकरोत्। भारतीयं कामिकेज ड्रोन 2.8 मीटर दीर्घं 3.5 मीटर पक्षयुतं वर्तते। नेशनल एरोस्पेस लैबोरेटरीज राष्ट्रीय वायुयान प्रयोगालय कामिकेज ड्रोन निर्माण मानव रहित साधनानि एतानि स्वदेश निर्मित इंजन द्वारा निर्मितानि 1000 किलोमीटर पर्यन्तम् एतेषु स्फोटकानि नेतुं शक्यन्ते। मानव नियन्त्रणेन निर्दिष्ट लक्ष्यस्य उपरि आक्रमणं कर्तुं शक्यते। एतादृशानि ड्रोन साधनानि इदानीं प्रचलितयोः रशिया उक्रेन गाजायां हमास इस्रेल संघर्षयोः अधिकतया उपयुज्यमानानि सन्ति। उपयुज्यमानानि वर्तन्ते। विशेषतः रशिया देशस्य सैनिकानाम् उपरि उक्रेन सैन्यम् अधिकम् एतानि उपयुङ्क्त। संस्कृतस्य परिज्ञाने वर्धते। भवतां सुखं पठनं च सुधर्माय प्रत्यहं क्रियते मुदा। प्रिय श्रोतारः पठामः पुनः नूतनवार्ताम्। कैलासं प्रहसने संस्कृतम्। बेंगलुरु टीपी कैलासम् इति सुप्रसिद्धः कन्नड भाषायाः लेखकः आसीत्। तस्य बहूनि प्रहसनानि सन्ति। कैलासं प्रहसने संस्कृतम् इति विषयमधिकृत्य प्रसिद्ध विनोदलेखकः कलाविद श्री एस नरसिंहमूर्तिः प्रस्तुतवान्। आयोजकः मैत्री संस्कृति प्रतिष्ठान संस्था। श्रावण मासस्य विशेष कार्यक्रमोऽयम् आसीत्। मित्राणि अग्रे पुनः पठामि।
एकस्मिन् दिने एव 15 साधनाः नवदेहली अमेरिका मूलीयः डेविड रस एकस्मिन् दिने एव 15 संख्यया गिन्नेस् पुस्तके स्वसाधनाः समयोजयत् एतावता एतस्य नाम्नि बुक ऑफ रिकॉर्ड्स मध्ये 50-200 साधनाः पञ्जीकृतानि वर्तन्ते शिवफलत्रयं निमेषे 98-100 वारम् अदशत् कृतक हस्त साहाय्येन कूपीद्वयस्य उपरि 10 वारं 2.09 इति क्षणेन लान् कन्दुकानि अवस्थापयत् पृष्ठतः शिक्य कन्दुकेन 30 क्षणे 38 वारं भित्तिम् अघट्टयत् 30 क्षणे हस्ताभ्याम् 1.50 मिलीलीटर जलं प्रैषयत् 5.38 इति क्षणेन 10 शौच पत्र वृत्तानि आरोहणे समयोजयत् गेन्दन् कन्दुकं कन्दुकद्वयं च जग्लिङ्ग् ग्रहणे एकनिमेषे 48-48-200 वारं सन्तुलनम् अकरोत्। प्रिय मित्राणि, एवं प्रकारेण सम्प्रति वार्ताः सर्वाः अत्रैव समाप्यन्ते। मिलामः पुनः अभिनववार्ताभिः सह श्वः। तावत् मङ्गलं भवतु। जयतु संस्कृतम, जयतु भारतम, नमो नमः। साथियों, पहली बार आप इस चैनल को देख रहे होंगे तो सब्सक्राइब करेंगे, बेल आइकन बटन को ऑन करेंगे और प्रतिदिन आप संस्कृत में समाचार यूं ही सरल संस्कृत संभाषण इस यूट्यूब चैनल के माध्यम से सुनते रहें।